मम प्रियाः देशवासिनः, नमस्कारः। षड्विंशत्यधिक-द्विसहस्रतमवर्षस्य एषः प्रथमः मन की बात इत्याख्यः कार्यक्रमः अस्ति। श्वः जनवरी मासस्य 26 दिनाङ्के वयं सर्वे गणतन्त्रदिवसपर्व आचरिष्यामः। एतस्मिन्नेव दिने अस्माकं संविधानं प्रवृत्तमासीत्। जनवरी मासीयः एषः 26 दिवसः अस्मभ्यं संविधाननिर्मातॄन् नन्तुम् अवसरं प्रददाति। जनवरी मासस्य 25तमः अद्यतनः दिवसः अपि अत्यन्तं विशिष्टः अस्ति। अद्य राष्ट्रिय मतदातृदिवसः अस्ति। मतदाता एव लोकतन्त्रस्य आत्मा भवति। सखायः, यदा कश्चन 18 वर्षदेशीयः भवति तदा सः मतदाता भवति, परं तस्य जीवनस्य सामान्यः अंशः एषः कदाचित् स्वीक्रियते। परमेषः अवसरः कस्यचिदपि भारतीयस्य कृते जीवनगतः अतिविशिष्टः पदक्रमः भवति। अतएव अत्यावश्यकं भवेत् यत् देशे मतदातरि जाते सति एतदर्थमुत्सवं वयम् आचरेम। यथा वयं जन्मदिने शुभकामनाः यच्छामः, उत्सवं च आचरामः, तथैव यदा कश्चन अपि युवा प्रथमवारं मतदाता जायेत तदा समग्र वसतिः, ग्रामः, नगरं वा सम्भूय तस्य अभिनन्दनं कुर्युः, मिष्टान्नानि च वितरेयुः। अनेन जनेषु मतदानं प्रति जागरूकता वर्धिष्यते। एतेन सहैव एषा भावना इतोपि सशक्ता भविष्यति यत् मतदातृत्वं कियन् महत्वपूर्णं भवति। सखायः, देशे ये अपि जनाः निर्वाचनप्रक्रियया सम्पृक्ताः भवन्ति, ये अस्माकं लोकतन्त्रं जीवत् स्थापयितुं लोके सामान्यस्तरे कार्यं कुर्वन्ति, अहं तेषां सर्वेषामपि अत्यन्तं प्रशंसां कर्तुमिच्छामि। अद्य मतदातृदिवसे अहं स्वीयान् युवसहयोगिनः प्रति पुनरपि आग्रहं करोमि यत् ते आयुषः 18 वर्षपूर्तौ मतदातृरूपेण आत्मनः पञ्जीयनम् अवश्यं कुर्युः। संविधानं प्रत्येकं नागरिकात् यस्याः कर्तव्यभावनायाः पालनपरामपेक्षां स्थापितवत्, अनेन ताः अपेक्षाः अपि पूर्णाः भवेयुः। अथ भारतस्य लोकतन्त्रमपि दृढं भवेत्। मम प्रियाः देशवासिनः, एतेषु दिनेषु अहं जनसञ्चारमाध्यमेषु एकं रुचिकरं विषयं पश्यन्नस्मि। जनाः 16-विंशतितमवर्षस्य स्मृतीः पुनः अद्यतनीः कुर्वन्तः सन्ति। तया भावनया एव अहमपि अद्य भवतां समक्षं स्वकं स्मृतिविशेषमुपस्थापयितुमिच्छामि। 10 वर्षेभ्यः पूर्वं 16-विंशतितमवर्षस्य जनवरी मासे वयमेकां महत्वाकांक्षी यात्रामारब्धवन्तः। तदा अस्माकमेषा अनुभूतिः आसीत् यत् भवतु नाम एषः लघुप्रयोगः, परमेषः युवा सन्ततिभ्यः देशस्य भविष्यार्थं च अतिमहत्वपूर्णं वर्तते। तदा केचन एतद्विषये नैव अवगतवन्तः यत् किमस्ति इदम्। सखायः, अहं यस्याः यात्रायाः विषये वदन्नस्मि सा अस्ति स्टार्टअप इंडिया इत्यस्य यात्रा। एतस्याः अद्भुतयात्रायाः नायकाः अस्माकं युवसहयोगिनः सन्ति। स्वीयात् सौविध्यक्षेत्रात् बहिरागत्य तैः ये नवाचाराः कृताः ते इतिहासे अंक्यन्ते। सखायः, अद्यत्वे भारते विश्वस्य तृतीयं सर्वतः बृहत्तमं नवोद्यमानां पारिस्थितिकी तन्त्रं निर्मितमस्ति। एते नवोद्यमाः पारम्परिकाः न सन्ति। अद्य एतादृशेषु क्षेत्रेषु एते नवोद्यमाः कार्यं कुर्वन्ति येषां विषये 10 वर्षेभ्यः पूर्वं कल्पनापि सम्भवा न आसीत्। AI, स्पेस, न्यूक्लियर एनर्जी, सेमीकंडक्टर्स, मोबिलिटी, ग्रीन हाइड्रोजन, बायोटेक्नोलॉजी प्रभृति क्षेत्राणि भवन्तः नामग्रहणं मात्रं कुर्वन्तु। तस्मिन् क्षेत्रे कश्चन भारतीयः नवोद्यमः अवश्यं कार्यरतः दृश्येत। अहं तान् सर्वानपि युवसहयोगिनः प्रति नमस्कारं करोमि ये केनचिदपि नवोद्यमेन सम्पृक्ताः सन्ति उत स्वकं नवोद्यमम् आरब्धुमिच्छन्ति। सखायः,
अद्य मन की बात इति कार्यक्रम माध्यमेन अहं देशवासिनः प्रति विशेषरूपेण उद्योग क्षेत्रीयान् नवोद्यमेषु सम्पृक्तान् यूनः प्रति एकमाग्रहम् अवश्यं कर्तुमिच्छामि। भारतस्य अर्थव्यवस्था तीव्रगत्या अग्रे वर्धमाना अस्ति। भारते विश्वस्य दृष्टिः अस्ति। एतादृशे काले अस्मासु सर्वेषु विशिष्टं बृहच्च दायित्वमपि अस्ति। तद्दायित्वमस्ति गुणवत्तायाम् अवधानस्य। भवति, भवेत्, भवतु नाम इत्थं हि कथनस्य युगं गतं सम्प्रति। आयान्तु ऐषमः पूर्णशक्त्या वयं गुणवत्तार्थम् अवधानं दद्याम। अस्माकं सर्वेषाम् एकम् एव मन्त्रः भवेत्। स च मन्त्रः भवेत् गुणवत्ता, गुणवत्ता अथ च गुणवत्ता इति। श्वः इत्यस्य अपेक्षया एव उत्तमा गुणवत्ता अद्य। वयं यत् किमपि निर्मायाम तस्य गुणवत्तावर्धनार्थं संकल्पयाम। भवतु नाम अस्माकं वस्त्रोद्योगः, प्रविधिः उत इलेक्ट्रॉनिक्स इति यन्त्राणि, कामं पुटकीकरणं वा भारतीयोत्पादानां पर्यायरूपा भवेत्। उत्कृष्टा गुणवत्ता। आयान्तु उत्कृष्टतां वयं स्वीयं प्रतीकचिह्नं कुर्याम। वयं संकल्पयेम यत् गुणवत्तायां न कापि न्यूनता भविष्यति, न च गुणवत्तायै अन्यथा सहमतिः। अथ अहं तु लालकिला इति रक्तदुर्गात् कथितवान् आसम्, जीरो डिफेक्ट जीरो इफेक्ट इत्येवं कृत्वा एव वयं विकसित भारत परां यात्रां तीव्रतया अग्रे सारयितुं शक्नुयाम। मम प्रियाः देशवासिनः, अस्माकं देशस्य जनाः अत्यन्तं नवाचारयुताः सन्ति। समस्यानां समाधानान्वेषणम् अस्माकं देशवासिनां स्वभावे अस्ति। केचन जनाः एतत् कार्यं नवोद्यमैः कुर्वन्ति, केचन च समाजस्य सामूहिक शक्तिद्वारा मार्गान्वेषणार्थं यतन्ते। एतादृश एव प्रयास विशेषः उत्तरप्रदेशस्य आजमगढ़ इति स्थानात् समक्षमागतः। इतः प्रवहमानायै तमसा नद्यै नूतनं जीवनं जनैः प्रदत्तमस्ति। तमसा केवलं नदी मात्रमेव न, अपि तु अस्माकं सांस्कृतिकाध्यात्मिकरिक्थानां सजीवधारा अस्ति। अयोध्यातः उद्भूय गंगायां विलीयमाना एषा नदी कदाचित् एतस्य क्षेत्रस्य वासिनां जनजीवनार्थम् आधारभूता भवति स्म। परं प्रदूषणस्य कारणेन एतस्याः अविरलप्रवाहः स्थगितं गतः आसीत्। अवमलेन अपशिष्टपदार्थैश्च एतस्याः नद्याः प्रवाहः अवरोधितः आसीत्। ततः परम् अत्रत्याः जनाः एतस्यै नूतनं जीवनं दातुम् अभियानं समारभन्त। नद्याः स्वच्छता कृता, अथ तीरेषु छायाप्रदाः फलदायकाः वृक्षाः आरोपितं गताः। स्थानीयवासिनः कर्तव्यभावनया एतस्मिन् कार्ये संलग्नाः, अथ सर्वेषां प्रयासैः नद्याः पुनरुद्धारः जातः। सखायः, जनसहभागितायाः एतादृशः एव प्रयासः आन्ध्रप्रदेशस्य अनन्तपुरे अपि दृष्टिं गतः। एतत् हि क्षेत्रं तादृशं क्षेत्रमस्ति यत् अनावृष्टेः गभीरसमस्यां सम्मुखीकरोति। अत्रत्या मृत्तिका रक्तवर्णाया अथ सिकता सदृशी अस्ति। एतदेव कारणं यत् जनाः जलाभावसमस्यामत्र सम्मुखीकुर्वन्ति। अत्रत्येषु अनेकेषु क्षेत्रेषु दीर्घकालं यावत् वृष्टिर्न भवति। अनेकवारं तु जनाः अनन्तपुरस्य तुलनां मरुभूमिगतया शुष्कतया अपि कुर्वन्ति। सखायः, एतस्याः समस्यायाः समाधानार्थं स्थानीयैः जनैः जलाशयानां स्वच्छतापरं संकल्पं स्व्यकूर्वन्। पुनः प्रशासनस्य सहयोगेन अत्र अनन्तनीरु संरक्षणम् इत्याख्या परियोजना अपि समारब्धा। एतस्य प्रयासस्य अन्तर्गतं 10,000 जलाशयाः जीवनं समाप्नुवन्। तेषु जलाशयेषु अधुना जलं भवति। एतेन सहैव 7,000 वृक्षाः अपि आरोपिताः। अभिप्रायः एषः यत् अनन्तपुरे जलसंरक्षणेन सह हरितिमा अपि अभिवृद्धा अस्ति। अत्रत्याः बालाः अधुना तरणस्य आनन्दमपि स्वीकुर्वन्ति। एकरीत्या कथयेम तर्हि अत्रत्यं पारिस्थितिकी तन्त्रं पुनरपि सर्वथा परिष्कृतं जातमिति। सखायः, आजमगढ़ भवतु अनन्तपुरं वा अथवा देशस्य अन्यत् किमपि स्थानम्, एतद्दृष्ट्वा मयि प्रसन्नता जायते यत् जनाः एकीभूय कर्तव्यभावेन महान्तं संकल्पं साधयन्ति। जनसहभागितायाः सामूहिकतायाश्च इयमेव भावना अस्माकं देशस्य महती शक्तिरस्ति। मम प्रियाः देशवासिनः,
अस्माकं देशे भक्तिगीतानि कीर्तनानि च शताब्दिभ्यः अस्माकं संस्कृतेः आत्मतत्त्वानि अवर्तन्त। अस्माभिः मन्दिरेषु भक्तिगीतानि श्रुतानि, कथाश्रवणकाले च तानि श्रुतानि। प्रत्येकं युगं स्वकालानुरूपं भक्तितत्त्वं जीवितवान्। अद्यतनीया वंशश्रेणी अपि नूतनं किमपि अद्भुतं करोति। अद्यतनीयैः युवकैः भक्तिः स्वानुभवेन जीवनशैल्या च साकं मेलिता अस्ति। अनया एव विचारधारया एका नूतना सांस्कृतिकी प्रवृत्तिः समुद्भूता। भवद्भिः सोशल मीडिया इत्यत्र ईदृशानि चलच्चित्राणि अवश्यं दृष्टानि स्युः। देशस्य विभिन्नेषु नगरेषु प्रभूत संख्यायां युवानः संघटिताः भवन्ति। मञ्चः सुसज्जितः भवति, प्रकाशो भवति, संगीतं भवति, सम्पूर्णं व्यवस्थापनं भवति, तथा च वातावरणं कस्यचित् संगीतोत्सवात् किञ्चिदपि न्यूनं न भवति। प्रतीयते यत् कोऽपि विशालः संगीतकार्यक्रमः प्रचलति, किन्तु तत्र यद् गीयते तत् पूर्णतन्मयतया निष्ठया लयेन च सह क्रियमाणं भक्तिगीतस्य गुञ्जनं भवति। एषः क्रमः अद्यत्वे भजन क्लबिंग इति कथ्यते। विशेषतः जेन जी मध्ये एषः तीव्रगत्या लोकप्रियः भवति। एतद् दृष्ट्वा सुखं भवति यत् एतेषु आयोजनेषु भक्तिगीतस्य गरिमा शुचिता च पाल्यते। भक्तिः लघुत्वेन न स्वीक्रियते, न च शब्दानां मर्यादा भग्ना भवति, न च भावस्य। मञ्चः आधुनिकः भवितुमर्हति, संगीतस्य प्रस्तुतिः भिन्ना भवितुमर्हति, किन्तु मूलभावना सैव भवति। अध्यात्मस्य एकः निरन्तरः प्रवाहः तत्र अनुभूयते। मम प्रियाः देशवासिनः, अद्य अस्माकं संस्कृतिः उत्सवाश्च विश्वस्मिन् स्वपरिचयं कारयन्ति। विश्वस्य प्रत्येकस्मिन् दिशि भारतस्य उत्सवाः महता उत्साहेन उल्लासेन च मन्यन्ते। सर्वविधां सांस्कृतिक सजीवतां रक्षितुमस्माकं भारतवंशीयानां भ्रातृभगिनीनां महत्वपूर्णं योगदानमस्ति। ते यत्र कुत्रापि सन्ति तत्र स्वसंस्कृतेः मूलभावनां संरक्षितवन्तः, तामग्रे च सारयन्ति। एतद् विषयं स्वीकृत्य मलेशिया देशे अपि अस्माकं भारतीय समुदायः अतीव श्लाघनीयं कार्यं करोति। एतद् ज्ञात्वा भवन्तः सुखदम् आश्चर्यमनुभविष्यन्ति यत् मलेशिया देशे 500 तमिलविद्यालयाः सन्ति। एतेषु तमिलभाषायाः अध्ययनेन अन्ये विषयाः अपि तमिलभाषायां पाठ्यन्ते। एतदतिरिच्य अत्र तेलुगु, पञ्जाबी सहितम् अन्य भारतीय भाषासु अपि बहु ध्यानं दीयते। सखायः, भारत मलेशिया देशयोर्मध्ये ऐतिहासिक सांस्कृतिक सम्बन्धानां दृढीकरणे एका संस्था महतीं भूमिकां निर्वहति। तस्याः नाम अस्ति मलेशिया इंडिया हेरिटेज सोसाइटी इति। विविध कार्यक्रमैः सह एषा संस्था एकस्याः हेरिटेज वॉक इत्यस्याः अपि आयोजनं करोति। अत्र उभयोः देशयोः योजकानां सांस्कृतिकस्थलानां ग्रहणं क्रियते। गते मासे मलेशिया देशे लाल पाड़ साड़ी इति प्रतिष्ठित पदयात्रा आयोजिता। अस्याः शाटिकायाः बंगप्रदेशस्य अस्माकं संस्कृत्या साकं विशेषः सम्बन्धः अस्ति। अस्मिन् कार्यक्रमे सर्वाधिक संख्यायां जनाः इमां शाटिकां धृतवन्तः इति कीर्तिमानं स्थापितम् अभवत्, यत् एतत् मलेशिया बुक ऑफ रिकॉर्ड्स मध्ये अंकितं जातम्। अस्मिन् नवसरे ओडिशी नृत्येन, बाउल संगीतेन च जनानां हृदयानि जितानि। अहं वक्तुं शक्नोमि, मलेशियायां निवसत्सु भारतीय प्रवासिषु गर्वान्वितोऽहम्। ते भारतं मलेशियां च परस्परं समीपतरम् आनयन्ति। मलेशिया देशस्य अस्माकं भारतवंशिभ्यः मम भूरिशः शुभकामनाः। मम प्रियाः देशवासिनः, वयं भारतस्य कस्मिंश्चिदपि भागे गच्छामः तत्र अस्माभिः किमपि असाधारणम् अभूतपूर्वम् अवश्यं दृश्यते। बहुवारं दृश्य प्रसार माध्यमस्य चाकचिक्ये एताः वार्ताः स्थानं न प्राप्नुवन्ति, किन्तु एताभिः ज्ञायते यत् अस्माकं समाजस्य वास्तविकी शक्तिः का अस्ति। एताभिः अस्माकं तेषां मूल्यपद्धतीनामपि निदर्शनं प्राप्यते, यत्र ऐक्यभावः सर्वोपरि अस्ति। गुजरात राज्यस्य बेचराजी क्षेत्रे चन्दनकी ग्रामस्य परम्परा स्वयमेव अनुपमा अस्ति। यद्यहं वदेयं यत् अत्रत्याः जनाः, विशेषतः वृद्धाः, स्वगृहेषु भोजनं न पचन्ति, तर्हि भवन्तः चकिताः भविष्यन्ति।
अस्य कारणमस्ति ग्रामस्य उत्तमा सामुदायिक पाकशाला इति। अस्यां सामुदायिक पाकशालायां सम्पूर्ण ग्रामस्य भोजनम् एकत्र पच्यते, तथा च जनाः एकत्र उपविश्य भोजनं कुर्वन्ति। विगत 15 वर्षेभ्यः एषा परम्परा अनारतं प्रचलति। न केवलमेतावत्, यदि कोऽपि जनः रुग्णः अस्ति तर्हि तस्य कृते टिफिन सेवापि उपलभ्यते, अर्थात् गृहप्रेषणस्य अपि पूर्णः प्रबन्धः अस्ति। ग्रामस्य एतत् सामूहिकं भोजनं जनान् आनन्देन पूरयति। एष उपक्रमः न केवलं जनान् परस्परं योजयति, अपि तु अनेन पारिवारिक भावना अपि वर्धते। सखायः, भारतस्य परिवार व्यवस्था अस्माकं परम्परायाः अभिन्नमङ्गमस्ति। विश्वस्य अनेकेषु देशेषु इयमतीव कौतूहलेन दृश्यते। बहुषु देशेषु एतादृशीं परिवार व्यवस्थां प्रति बहु सम्मानभावः अस्ति। कानिचित् दिनानि पूर्वमेव मम भ्राता UAE इत्यस्य राष्ट्रपतिः महामहिम शेख मोहम्मद बिन जायद अल नाहयान महोदयः भारतमागतवान्। सः उक्तवान् यत् UAE इत्ययं देशः 26-20 परिवारवर्षम् इति रूपेण आचरिष्यति। उद्देश्यं यत् तत्रत्यानां जनानां मध्ये सौहार्दं, सामुदायिक भावना च अधिका दृढा भवेत्। वस्तुतः एषः अतीव श्लाघनीयः उपक्रमः अस्ति। सखायः, यदा परिवारस्य, समाजस्य च शक्तिः संयुक्ता भवति तदा वयं महान्तं संकटमपि पराजेतुं शक्नुमः। मया अनन्तनागस्य शेखगुण्डग्रामस्य विषये संज्ञानं प्राप्तम्। अत्र मादकद्रव्याणि, तमाखुः, धूम्रदण्डिका, मद्यपानं च सम्बद्धाः समस्याः अत्यधिकं वर्धिताः आसन्। एतत् सर्वं दृष्ट्वा अत्रत्याः मीर जाफर महोदयाः तथा व्याकुलाः अभवन् यत् तैः इमां समस्यां दूरीकर्तुं निश्चयः कृतः। तैः ग्रामस्य युवकेभ्यः आरभ्य वृद्धपर्यन्तं सर्वे संघटिताः। तेषामस्य प्रयासस्य प्रभावः एतादृशः अभवत् यत् तत्रत्याः आपणिकाः तमाखु उत्पादानां विक्रयणमेव स्थगितवन्तः। अनेन प्रयासेन मादकद्रव्याणां संकटानां विषयेपि जनेषु जागरूकता वर्धिता। सखायः, अस्माकं देशे एतादृश्योऽपि बह्व्यः संस्थाः सन्ति याः दीर्घकालात् निस्वार्थभावेन समाजसेवायां निरताः सन्ति। पश्चिमबङ्गालराज्यस्य पूर्व मेदिनीपुर जनपदे फरीदपुर नाम्नि स्थले एका संस्था वर्तते। तस्याः नाम विवेकानन्द लोक शिक्षा निकेतनम् इति। एषा संस्था 40 वर्षेभ्यः बालकानां, वृद्धानां च पालन पोषण कार्येषु सततं संलग्ना अस्ति। गुरुकुल पद्धत्या शिक्षा प्रदानम्, अध्यापकानां प्रशिक्षणं च कृत्वा सा संस्था समाज कल्याण सम्बद्धेषु अनेकेषु पुण्यकर्मसु अपि प्रवृत्ता अस्ति। मम अभिलाषा अस्ति यत् निस्वार्थ सेवायाः एषः भावः देशवासिनां मध्ये निरन्तरं वर्धमानः, अधिकाधिकं सशक्तश्च भवतु। मम प्रियाः देशवासिनः, मन की बात इति कार्यक्रमे वयं निरन्तरं स्वच्छतायाः विषयमुद्भावयामः। अस्माकं युवजनाः स्वपरिसरस्य स्वच्छता विषये अत्यन्तं जागरूकाः सन्ति इति दृष्ट्वा मम हृदयं गर्वेण पूर्यते। अरुणाचलप्रदेशे घटितस्य एकस्य अद्भुतस्य प्रयत्नस्य विषये मया संज्ञानं प्राप्तम्। अरुणाचलप्रदेशः सा भूमिः अस्ति यत्र अस्माकं देशे प्रथमतः सूर्यरश्मयः पतन्ति। तत्र जनाः जय हिन्द इत्युक्त्वा परस्परमभिवादनं कुर्वन्ति। तत्रैव ईटानगरे युवजनानाम् एकः समूहः तेषां प्रदेशानां स्वच्छतार्थं संघटितः अभवत्, येषु सविशेषं स्वच्छतायाः अपेक्षा आसीत्। एते युवजनाः विभिन्नेषु नगरेषु सार्वजनिकस्थानानां शुचिता सम्भारणं स्वध्येयरूपेण स्वीकृतवन्तः। ततः परम् ईटानगरं, नाहरलागुनं, दोयिमुखं, सेप्पा, पालिन्, पासीघाट इत्यादिषु स्थलेष्वपि एतदभियानं सञ्चालितम्। एते युवानः अद्य पर्यन्तं प्रायः 11 लक्ष किलोग्राम मितानि अपशिष्टानि सम्मार्जितवन्तः। चिन्तयन्तु सखायः, युवानां सामूहिक प्रयत्नेन 11 लक्ष किलोग्राम मितानि अपशिष्टानि अपसारितानि। सखायः, असमप्रदेशस्य अन्यदपि उदाहरणं वर्तते। असमस्य नागाँव नगरे तत्र पुरातन्या एकया वीथ्या जनाः भावनात्मकरूपेण सम्बद्धाः सन्ति। तत्र केचन जनाः सम्भूय स्ववीथीनां सम्मार्जनस्य सङ्कल्पं कृतवन्तः। शनैः शनैः अन्येऽपि जनाः तैः साकं संयुक्ताः अभवन्। एवं तादृशः एकः गणः निर्मितः।
यो वीथिभ्यः बहु अवकरमपाकरोत्। सखायः एतादृश एव प्रयासः बेंगलुरु नगरेऽपि क्रियते। बेंगलुरु नगरे सोफा वेस्ट इत्येतत् अपशिष्टम् एका महती समस्या जाता। अतः केचन व्यवसायिनः सम्भूय स्वकीये नैव प्रकारेण अस्याः समस्यायाः समाधानं कुर्वन्ति। सखायः अद्य अनेकेषु नगरेषु तादृशाः गणाः सन्ति ये लैंडफिल वेस्ट इति भूमिपूर्णापशिष्टस्य पुनश्चक्रण कार्ये निरताः सन्ति। चेन्नई नगरेऽपि एतादृशः एकः गणः अत्यन्तम् उत्तमं कार्यं कृतवान्। एतैः उदाहरणैः स्पष्टं भवति यत् स्वच्छतया सम्बद्धः प्रत्येकं प्रयासः कियान् महत्वपूर्णः अस्ति। अस्माभिः स्वच्छतायै वैयक्तिकतया सामूहिकतया वा स्वप्रयासाः वर्धनीयाः, तदैव अस्माकं नगराणि अत्यधिकानि सुन्दराणि भविष्यन्ति। मम प्रियाः देशवासिनः, यदा पर्यावरण संरक्षणस्य चर्चा भवति तदा प्रायः अस्माकं मनसि महत्यो योजनाः, विशालानि अभियानानि, महन्ति संघटनानि च स्मरणं यान्ति। परं कदाचित् परिवर्तनस्य आरम्भः अतीव साधारणेन प्रकारेण भवति। एकेन जनेन, एकेन क्षेत्रेण, एकेन पदेन वा निरन्तरं कृताभिः लघुभिः प्रयत्नैरपि महन्ति परिवर्तनानि सम्भवन्ति। पश्चिम बंग प्रदेशस्य कूच बिहार निवासी बेनोय दास महोदयस्य प्रयासः अस्यैव उत्कृष्टम् उदाहरणम्। विगतेषु बहुषु वर्षेषु सः एकाकी एव स्वजनपदं हरितं कर्तुं प्रयत्नशीलः अभवत्। बेनोय दास महोदयेन सहस्रशः वृक्षाणि रोपितानि। बहुशः आपादपक्रयात् रोपण पालन परिवर्धन पर्यन्तं समस्तः व्ययः तेन स्वयमेव कृतः। यत्र आवश्यकता अभवत् तत्र स्थानीय जनैः, छात्रैः, नगरपालिकाभिश्च सह मिलित्वा कार्यं कृतम्। तस्य प्रयासैः मार्गपार्श्वेषु श्यामलता अधिकतरा जाता। सखायः मध्यप्रदेशस्य पन्ना जनपदे जगदीश प्रसाद अहिरवार महोदयस्य प्रयासोऽपि अत्यन्तं प्रशंसनीयः अस्ति। सः वनेभ्यः बीट गार्ड इति गुल्म प्रहरी रूपेण स्वसेवां ददाति। एकदा निरीक्षणक्रमे तेन अनुभूतं यद् वने विद्यमानानां बहूनां औषधीयपादपानां विषये कापि व्यवस्थिताः सूचनाः कुत्रापि न लिखिताः सन्ति। जगदीश महोदयः एताः सूचनाः आगामि सन्ततिभ्यः सम्प्रेषयितुमिच्छत्। अतः स औषधीयपादपानाम् अभिज्ञानं कृत्वा तेषाम् अभिलेखनकार्यं समारब्धवान्। तेन सपादशताधिकानाम् औषधीयपादपानां परिचयः कृतः। प्रत्येकं पादपस्य चित्राणां, नाम्नाम्, उपयोगानां, प्राप्तिस्थानानां च विवरणं तेन सङ्गृहीतम्। तेन सङ्गृहीता एषा सूचना वन विभागेन सङ्कलिता, ग्रन्थरूपेण प्रकाशिता च। अस्यां पुस्तिकायां निहितानि विवरणानि अद्य शोधकर्तॄणां, छात्राणां, वनाधिकारिणां च कृते अत्यन्तम् उपयोगिनी सन्ति। सखायः पर्यावरण संरक्षणस्य एषा एव भावना अद्य व्यापकस्तरेऽपि दृश्यते। अनेनैव चिन्तनेन साकम् एकः वृक्षः मातुर्नाम इति देशव्यापिनम् अभियानं सञ्चालितमस्ति। अनेनाभियानेन अद्य कोटिशः जनाः संयुक्ताः सन्ति। साम्प्रतं यावत् देशे 200 कोटि अधिक वृक्षाः अपि रोपिताः सन्ति। एतत् सूचयति यत् पर्यावरण संरक्षण विषये जनाः अधुना अधिकं जागरूकाः सन्ति, केनचिदपि प्रकारेण स्वयोगदानं कर्तुमिच्छन्ति। मम प्रियाः देशवासिनः, अहं भवतां सर्वेषाम् अन्यस्मिन्नपि विषये सविशेषं प्रशंसां कर्तुमिच्छामि। तत्कारणमस्ति मिलेट्स् अर्थात् श्री अन्नम्। एतत् दृष्ट्वा मम महती हर्षानुभूतिर्वर्तते यत् श्री अन्नं प्रति देशवासिनाम् अनुरागः अनारतं वर्तते। यद्यपि अस्माभिः अस्य शताब्दस्य 23तमवर्षं मिलेट् इयर् इति घोषितमासीत्, तथापि अद्य 3 वर्षानन्तरमपि देशे विदेशे च अस्मिन् विषये यः उत्साहः, या च प्रतिबद्धता दृश्यते, सा अत्यन्तं प्रेरणादायिनी अस्ति। सखायः तमिलनाडु प्रदेशस्य कल्लकुरिचि जनपदे महिला कृषिकानाम् एकः समूहः प्रेरणास्रोतः अभवत्। अत्र पेरियापालयम मिलेट् FPC इत्यनेन समं प्रायः 800 महिला कृषिकाः संयुक्ताः सन्ति। श्री अन्नानां परिवर्धित लोकप्रियतां दृष्ट्वा एताभिः नारीभिः श्री अन्न परिष्करणैकांशः स्थापितः। अधुना ताः श्री अन्न निर्मितानि उत्पादनानि प्रत्यक्षं विपणिषु प्रेषयन्ति। सखायः
राजस्थानप्रदेशस्य रामसर नगरेऽपि कृषकाः श्री अन्न विषये नूतन प्रयोगान् कुर्वन्ति। अत्रत्यया रामसर कार्बनिक कृषक उत्पादक संयंत्रम् इत्यनया संस्थया सह 900 कृषकाः संयुक्ताः सन्ति। एते कृषकाः मुख्यतया प्रियङ्गवन्नस्य कृषिं कुर्वन्ति। अत्र प्रियङ्गुं संस्कृत्य भोजनाय सद्यः निर्मितानि मोदकानि निर्मीयन्ते, येषां विपणौ महती याचना वर्तते। न केवलं तदेव, सखायः एतद् ज्ञात्वा मम विशेषो हर्षो जायते यत् अद्यत्वे अनेके देवालयाः सन्ति ये स्वप्रसादेषु केवलं श्री अन्नस्य एव उपयोगं कुर्वन्ति। अहं तेषां सर्वेषां देवालय व्यवस्थापकानाम् अस्य प्रशंसनीयस्य पादक्षेपस्य कृते हृदयेन अभिनन्दनं करोमि। सखायः मिलेट्स् इति श्री अन्न रूपेण न केवलम् अन्नदातॄणां धनागमं वर्धयन्ति, अपितु जनानां स्वास्थ्य परिष्करणस्य अपि सुनिश्चिततां जनयन्ति। मिलेट्स् इति श्री अन्नानि पोषण तत्त्वैः परिपूर्णानि सन्ति। सुपर फूड इति श्रेष्ठ भोजनानि च सन्ति। अस्माकं देशे शीतर्तुः खाद्यपान दृष्ट्या अत्यन्तम् अनुकूलः मन्यते। अतः एतेषु दिनेषु अस्माभिः श्री अन्नस्य सेवनम् अवश्यमेव कर्तव्यम्। मम प्रियाः देशवासिनः, मन की बात इत्यस्मिन् पुनरपि एकवारं विविध विषयेषु अस्माभिः परिचर्चां कर्तुम् अवसरः लब्धः। एषः कार्यक्रमः अस्मभ्यः स्वदेशस्य उपलब्धीनाम् अनुभवं कर्तुं तासां च कीर्तनाय अवसरं प्रददाति। फेब्रुवरी मासे एतादृश एव अन्योऽपि अवसरः आगच्छति। आगामि मासे इंडिया AI इम्पैक्ट समिट इति सम्मेलनम् आयोज्यते। अस्मिन् सम्मेलने विश्वस्य विविध देशेभ्यः विशेषतः प्रौद्योगिकी क्षेत्रे संलग्नाः विशेषज्ञाः भारतम् आगमिष्यन्ति। एतत् सम्मेलनं कृत्रिम बुद्धिमत्ता क्षेत्रे भारतस्य प्रगतिम् उपलब्धींश्चापि प्रकाशयिष्यति। अहमस्मिन् सम्मेलने भागं गृह्णतां सर्वेषां प्रति हार्दमभिनन्दनं करोमि। आगामि मासे मन की बात कार्यक्रमे इंडिया AI इम्पैक्ट समिट विषये वयम् अवश्यं चर्चां करिष्यामः। देशवासिनां च केषाञ्चन अन्येषाम् उपलब्धीनामपि चर्चां करिष्यामः। तावत् पर्यन्तं मन की बात इति कार्यक्रमात् मह्यम् आपृच्छां विदां ददातु। श्वः आगामिने गणतन्त्र दिवसाय पुनरपि भवतां सर्वेषां प्रति मम हार्दाः शुभाशयाः। धन्यवादः। आप देख रहे हैं DD भारती। टिंग टिंग।